समिधो भवन्त्योर्त्वा शुक्रा ज्योतिगुष्यग्नेः तमासो प्रतीकस्य सूनोः ततो न पादसुरो विश्ववेदा देवो देवेषु देवः पथानक्ति मत्वा घृतेन मत्वा यज्ञन्नक्षते प्रीणानो न राजगोसो अग्ने सुकृत्तेवः सविता विश्ववारः अच्छायमेति शमसा घृतेनेणानो वह्निर्नमसा अग्निदुसृजो अध्वरेषु प्रयत्सु स यक्षदस्य महिमानमग्नेस्त्वमन्द्रासु प्रयसः वसुश्चेदिष्ठो वसुधातमश्च द्वारो देवीरम्बस्य विश्वे व्रता ददन्ते अग्नेः उरुव्य च सोधाम्नापत्यमानाः ते अस्य योषणे दिव्येन योनामुषासा नक्ता इमै यज्ञमवतामत्परन्नः देव्या होतारा ओत्थमत्परन्नोऽग्नेर्जिह्वामभिगृणीतम् कृणुतन्नः स्विष्टिम् तिस्रो देवीर्परिहिरेतगो सदन्विणा सरस्वती भारती मही गृणाना तन्नस्तु रेपमद्भुतम् पुरुक्षुत्पष्टा सुवीरम् रायस्पोषम् विश्यतु नाभिमस्मि वनस्पतेव सृजारणस्मना देवेषु अग्निर्हव्यगोषमिता सोदयाति अग्ने स्वाहा कृणुहि जातवेद इन्द्राय हव्यम् विश्वे देवा हविरिदञ्जुषन्ता हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीमुतेम कस्मै देवाय हविषा विधेम यः प्राणतो निविशतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्च दुष्पदः कस्मै देवाय हविषा विधेम य आत्मदा बलदायस्य विश्व उपासते प्रशिषय्यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम यस्येमे हिमवन्तो महित्वा यस्य समुद्रगोरसया सहाहुः यस्येमा प्रदिशो यस्य बाहू कस्मै देवाय हविषा विधेम यं क्रन्दसि अवसादस्तभाने अभ्येक्षेताम् मनसा रेजमाने यत्राधिसूर उदितौ येति कस्मै देवाय हविषा विधेम येन द्यौरुग्रा पृथिवी च दृढे येन सुवस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम आपोहयन्महतीर्विश्वमायम् दक्षम् तथा जनयन्तीरग्निम् ततो देवानाम् निरवर्तता सुरेकः कस्मै देवाय हविषा विधेम यश्चिदापो महिना पर्यपश्यद्दक्षम् दधाना जनयन्तीरग्निम् यो देवेष्वधि देव एक आसीत् तस्मै देवाय हविषा विधेम वसूनान्त्वाधीतेन रुद्राणामूर्म्या आदित्या
विश्वेशाम् देवानाम् क्रतुनाम् मरुतामेम् राजुहोमि स्वाहा अभिभूतिरहमागमम् इन्द्रसखा स्वायुधः आस्वाशासु दुष्वहः इदम् वर्चो अग्निना दत्तमागात् यशो भर्गः सह ओजो बलञ्च दीर्घायुत्वा यशतशारदाय प्रतिगृह्णामि महते वीर्याय आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि सर्वम् आयुर्भूयात् सर्वमायुर्गेशम् भूर्भुवः सुवः अग्निर्धर्मेण नारः मृत्युर्धर्मेणान्नपतिः ब्रह्म क्षत्रज्ञ स्वाहा प्रजापतिः प्रणेता बृहस्पतिः पुर एता यमः पन्थाः चन्द्रमाः पुनरसु स्वाहा अग्निरन्नादोऽन्नपतिः अन्नाद्यमस्मिनु यज्ञे यजमानाय ददातु स्वाहा सोमो राजा राजपतिः राज्यमस्मिनु यज्ञे यजमानाय ददातु स्वाहा वरुणः सम्राट् सम्राट्पतिः साम्राज्यमस्मिनु यज्ञे यजमानाय ददातु स्वाहा मित्रः क्षत्रं क्षत्रपतिः क्षत्रमस्मिनु यज्ञे यजमानाय ददातु स्वाहा इन्द्रो बलं बलपतिः बलमस्मिनु यज्ञे यजमानाय ददातु स्वाहा बृहस्पतिर्ब्रह्म ब्रह्मपतिः ब्रह्मास्मिनु यज्ञे यजमानाय ददातु स्वाहा सविता राष्ट्रगो राष्ट्रपतिः राष्ट्रमस्मिनु यज्ञे यजमानाय ददातु स्वाहा पूषाभिषां विट्पतिः विषमस्मिनु यज्ञे यजमानाय ददातु स्वाहा सरस्वती पुष्टिः पुष्टिपत्नी पुष्टिमस्मिनु यज्ञे यजमानाय ददातु स्वाहा त्वष्टा पशूनां मिथुना नागोरूपकृद्रूपपतिः रूपेणास्मिनु यज्ञे यजमानाय पशून् ददातु स्वाहा श्रियमेव वरुन्धे शीते वाते पुनन्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् Thank you.
ಅಲ ವಿಜಯ ರಾಘವುಡು ಕೋಡಿಮಿ ಕೊನುಗುನ ಪೊದರೆ ಚೆಲಿಯ ಬೋಡಿಮಿ ಕೊನುಗುನ ಪೊದರೆ ಭಜನ ತುಡಿ ವೇದಂ ಬ್ರಹ್ಮನಿ
ಮಾಡಿನಾ. ಸಕಲ ಶಾಂತಿ ಕರಮು ಸರ್ವೇಶ ಸಕಲ ಶಾಂತಿ ಕರಮು ಸರ್ವೇಶ ಸಕಲ ಶಾಂತಿ ಕರಮು ಸರ್ವೇಶ ಸಕಲ ಶಾಂತಿ ಕರಮು ಸರ್ವೇಶ ದೀಪೈ ಭಕ್ತಿ ಸರ್ವೇಶ ಸಕಲ ಶಾಂತಿ ಕರಮು ಸರ್ವೇಶ ದೀಪೈ ಭಕ್ತಿ ಸರ್ವೇಶ ಸಕಲ ಶಾಂತಿ ಕರಮು ಸರ್ವೇಶ ಬುದ್ಧಿ ಮರಿಯಂತ ತಲಚಿನ ಮನಸ್ಸುಲು ಪಾಪ ಬುದ್ಧಿ ಮರಿಯಂತ ತಲಚಿನ ನೀನು ತಲಚಿನದನೆ ನೀರೌನು ಮನಸ್ಸುಲು ಪಾಪ ಬುದ್ಧಿ ಮರಿಯಂತ ತಲಚಿನ ನೀನು ತಲಚಿನದನೆ ರೌನು ಕನು ಬೊಂದ ಪಾಪ ಮೂಲು ಕಡಲೇರಿ ವೈನಾನು ಕನು ಬೊಂದ ಪಾಪ ಮೂಲು ಕಡಲೇರಿ ವೈನಾನು ಕರುಳನ್ನು ಜೂಚಿದ ಕಡಕು ತೋಲವು ಶಾಂತಿ ಕರಮು ಕಾಯಮು ನಜೇಸೇಟಿ ಧರ್ಮಪು ಪಾಪಮುಲಲ್ಲ ಕಾಯಮು ನೀ ಮುದ್ರಲಚೆ ಗ್ರಕನವೀಡು ಕಾಯಮು ನಜೇಸೇಟಿ ಕರ್ಮವು ಪಾಪ ಮುಲಲ್ಲ ಕಾಯವು ನೀ ಮುದ್ರಲಜೆ ಕನವೀದು ಎಡ ವೇಂಕಟ
రామచంద్రుడితడు రఘువీరుడు రామచంద్రుడితడు రఘువీరుడు కామిత ఫలమూలియగలిగె నిల్దరికి రామచంద్రుడితడు రఘువీరుడు గౌతమ భార్య పాలిమికామధేనుడితడు కాతల కౌశికు పాలి కల్ప వృక్షము గౌతమ భార్య కౌశికుపాలి కల్ప వృషము సీతాదేవి పాలిటి చిరుతామణి దడు ఈతడు దాసుల పాలిటి జగపర దైవము సీతాదేవి పాలిటి చిరుతామణి దడు ఈతడు దాసుల పాలిటి జగపర దైవము రామచంద్రుడితడు రఘువీ సుగ్రీవు పాలి పరమ బౌధుమితడు సరి హనుమంతు పాలి సామ్రాజ్యము పరగ సుగ్రీవు పాలి పరమ బౌధుమితడు సరి హనుమంతు పాలి సామ్రాజ్యము నిరతి విభీషణుని పాలి విధానము శబరి పాలి తత్వగురహస్యము అలరి గుని పాలి ఆది మూలము కలప శబరి పాలి తత్వగురహస్యము అలరి గుని పాలి ఆది మూలము కలడన్న వారి పాలి కర్ణుల నుడి మూడి వెలయ శ్రీ వెంకటాద్రి
Amen.
ವೀಣಾವೆಂಕಟೇಶಂ ನನಾಥೋದನಾಥ ಸದಾ ವೆಂಕಟೇಶಂ ಸ್ಮರಾಮಿ ಸ್ಮರಾಮಿ ಹರೇ ವೆಂಕಟೇಶ ಪ್ರಸೀದ ಪ್ರಸೀದ ಪ್ರಿಯಂ ವೆಂಕಟೇಶ ಪ್ರಯಚ್ಛ ಪ್ರಯಚ್ಛ